श्री सदाशिवकवचस्तोत्रम् श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद्भद्रे यदि क्षेदात्मनो हितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम् श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो
दक्षिणः परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामरणबीजरूपो हृदनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः। सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु। वामदेवः पश्चिमास्यं सदा मे परिरक्षतु। उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभं। प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात्। पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः। कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं। कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं। युद्धे च जयमाप्नोति द्यूते वादे च साधकः। कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं शिरसा यस्तु धारयेद्यतमानसः। करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः। भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां। रजतोदरसंविष्टां कृत्वा वा धारयेत्सुधीः। सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक्। यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन। शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्। अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। नादेयं कस्यचिद्भद्रे यदीक्षेदात्मनो हितं। यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं। तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित। सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय। सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः। सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः। शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः। षडक्षरस्वरूपो मे वदनं तु महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु। मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा। वटमूलं समासीनो दक्षिणामूर्तिरव्ययः। सदा मां सर्वदः पातु षट्त्रिंशारणस्वरूपधृक्। द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामरणबीजरूपो हृदनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः। सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु। वामदेवः पश्चिमास्यं सदा मे परिरक्षतु। उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभं। प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात्। पूजाकाले पठेद्यस्तु
कवचं साधकोत्तमः। कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं। कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं। युद्धे च जयमाप्नोति द्यूते वादे च साधकः। कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं शिरसा यस्तु धारयेद्यतमानसः। करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः। भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां। रजतोदरसंविष्टां कृत्वा वा धारयेत्सुधीः। सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक्। यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन। शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्। अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। नादेयं कस्यचिद्भद्रे यदीक्षेदात्मनो हितं। यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं। तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित। सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय। सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः। सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः। शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः। षडक्षरस्वरूपो मे वदनं तु महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु। मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा। वटमूलं समासीनो दक्षिणामूर्तिरव्ययः। सदा मां सर्वदः पातु षट्त्रिंशारणस्वरूपधृक्। द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामरणबीजरूपो हृदनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः। सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु। वामदेवः पश्चिमास्यं सदा मे परिरक्षतु। उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभं। प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात्। पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः। कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं। कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं। युद्धे च जयमाप्नोति द्यूते वादे च साधकः। कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं शिरसा यस्तु धारयेद्यतमानसः। करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः। भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां। रजतोदरसंविष्टां कृत्वा वा धारयेत्सुधीः। सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक्। यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन। शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्। अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। नादेयं कस्यचिद्भद्रे
यदीक्षेदात्मनो हितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद्भद्रे यदीक्षेदात्मनो हितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु
मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद्भद्रे यदीक्षेदात्मनो हितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम् श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु
उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद् भद्रे यदि क्षेदात्मनोहितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम् श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन
शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद् भद्रे यदीक्षेदात्मनो हितं। यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः। शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा। वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु। षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु। वामदेवः पश्चिमास्यं सदा मे परिरक्षतु। उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात्। पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं। कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः। कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः। भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः। सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन। शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद् भद्रे यदीक्षेदात्मनो हितं। यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः।
शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद् भद्रे यदीक्षेदात्मनो हितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीशिवार्पणमस्तु। श्रीसदाशिवकवचस्तोत्रम् श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंसारणस्वरूपधृक् द्वाविशाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामरणबीजरूपो हृदनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा
दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधिको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं नाप्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं नादेयं कस्यचिद् भद्रे यदि क्षेदात्मनोहितं यो अर्चयेन् गन्धपुष्पाद्यैः कवचन्मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीशिवार्पणमस्तु।